Halo. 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 वैष्णव्यो सावित्रवाः प्रसवात्मो नाम पावित्रेण सो यस्य रश्मिभिः तस्य ते पावित्रपते पावित्रपोतस्याजकामः पुणे तच्चके अम्बा सहोत्पन्ना परमेष्टि निसर्गजा सर्वाणि पापानि दर्भस्वस्ति करो भवा सर्वकार्याणि अशुभानि च जन्म प्रभृतिः पापानि नाशने पुण्यदायका। ॐ ह्रीं आत्मने नमः। ॐ ह्रीं जीवात्मने नमः। ह्रीं परमात्मने मणे नमः। ॐ ह्रीं आत्मत्वाय नमः। नमः। ह्रीं सुदत्ताय नमः। नमः। परमं परगं सदा पश्यन्ति सोरायः दिवेव दशोनातताम्बा पवित्रो वा सर्वावस्थान् गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सवाज्याभ्यन्तरः शुचिः। माधवो वाचि माधवो माधवो हृदि स्मरन्ति साधवः सर्वे सर्वकार्येषु माधवः। मङ्गल्ये शिव सर्वमङ्गलमाङ्गल्यं वरेण्यं वरदां शुभां नारायणां नमस्कृत्यां सर्वकर्माणि कारये। एतेभ्यो गन्धादिभ्यो नमः। गन्धादिभ्यो नमः। एतेभ्यो गन्धादिभ्यो नमः। पुष्पे एतेभ्यो गन्धादिभ्यो नमः। देवाय श्री विष्णवे नमः। दानाय देवदेवी गणेभ्यो नमः। वस्तु महापुष्पे स्वपुष्पे पुष्प संभवे पुष्पचयावकर्णे च हुं फट् स्वाहा। वनजातानि वायुना चन्द्रसूर्ययो पुष्पां यथा क्लेति पुष्पशुद्धिं प्रजायते। नामासि सदा तं केशवप्रियां केशवार्थिचिनो नित्यं वरदा भव शोभने। तथा कुलब्रवीत्रङ्गीं कलोमलविनाशिनीं जगद्धात्रीं विशलं भक्तिं प्रदायिनीं ॐ कण्डात् कण्डात् परो भन्ते परसं परुकः परुकस्परि एवानो दुर्गे तनुसहस्रेण सतेन च। ॐ गन्धद्वारं दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रिया। बहिर्मण्डलाय नमः। एते गन्धपुष्पे ॐ आदर्शक्तये नमः। ॐ भगीरथये नमः। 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 ॐ कल्पवृक्षाय नमः। ॐ रत्नसिंहासनाय नमः। ॐ धर्माय नमः। जय नमः। नमः। मणि नमः। मणि नमः। ते नमः। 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 अंतरात्मने नमः। परमात्मने नमः। ॐ गंगा। नमः। गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। मुख्या वै प्रदायिन्यै गंगा वै नमः। गंगा नमः। अर्घाय नमः। तस्मै अर्घाय नमः। इति गन्धपुष्पे तस्मै अर्घाय नमः। इति गन्धपुष्पे एतादधिपतये देवाय श्री विष्णवे नमः। संप्रदानाय श्री सूर्यनारायणाय नमः। ओम विभास्पते ब्रह्मण भास्वते विष्णु तेजसे जगत् सवित्रे शोचये सवित्रे कर्मदायिने नमः। परम ब्रह्मणे श्री सरजाय नमः। नरयसा वर्तमानो निवेशायान्नवितान्वर्तज्ज हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन्न। नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तेस्तु प्रभाकर नमोऽस्तु ते। जवा कुसुम सङ्काशं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतस्मि दिवाकर। त्रिपुरान्तकारे बाणो ससेवो मे सुतो बुधस्य गुरस्य शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। सूर्या सूर्यमतेन्दुरोच्चवदवे सर्वमङ्गलं मङ्गलं सद्बुद्धिं च बुधो गुरुश्च गुरुता शुक्रं सुखं संसने राहुर्बाहुबलं करोतु सततं केतुं कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु मम ते सर्वे लोकलाग्रहा। ॐ एते गन्धपुष्पे ॐ श्रीनाथ गुरवे नमः। ॐ गणेशादि सर्वदेवताभ्यो नमः। शिवादि पंचदेवताभ्यो नमः। आदित्यादि नवग्रहेभ्यो नमः। पालेभ्यो नमः। नमः। ताभ्यो नमः। दशावतारेभ्यो नमः। मनसा वै नमः। नमः। शीतला वै नमः। दया वै नमः। विजया वै नमः। गंगादितीर्थेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो प्रीताय श्रीमन् गणाधिपतये नमः। ओम कर्तव्यसमेन गणपत्यादि नाना देवता पूजा सहिताय श्री श्रीमत् महाकाल भैरव सहिताय दक्षिणकालिका पूजा कर्मणि ओम पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं भवन्तो ब्रुवन्तो ओम पुण्याहं ओम पुण्याहं बोलो नमो कर्तव्यस्मिन् गणपत्यादि नाना देवता पूजा सहित काल भैरव सहित श्रीमद् दक्षिणा कालिका पूजा कर्मणि ओम स्वस्ति भवन्तो ब्रुवन्तो ओम स्वस्ति भवन्तो ब्रुवन्तो ओम स्वस्ति भवन्तो ब्रुवन्तो ओम स्वस्ति ओम स्वस्ति ओम स्वस्ति। ओम कर्तव्यस्मिन् गणपत्यादि नरदेवता पूजा सहित श्रीमद् काल भैरव सहित दक्षिणा कालिका पूजा। ओम वृद्धिं भवन्त ब्रुवन्तो वृद्धिं भवन्त ब्रुवन्तो वृद्धिं भवन्त ब्रुवन्तो वृद्धताम् ओम वृद्धताम् ओम वृद्धताम्। न भद्राः क्रतवो जन्तु विश्वातो दवधासो अपरेता सौदवेदाः देवानो यथा सदविद्भिः आसन्नप्रायो भो रक्षितारो दिवे दिवे देवाना नगरासो मातृजो याता देवाना नवरात्रिरविना निवसतां देवाना गुंसतियमुपासे धीमाभय देवाना आयः प्रतिरन्तो देवासे तान् कुर्वायात् निवेदाहो बाहे वायां भागां मित्रमदितिं दक्षमश्रीधाम अर्जवनं दारुणगुं सोममश्रीना सरस्वतीनः सुभगामयस्करत तन्न वातु वायो भुवातु भेखज तन् माता पृथिवी तत्पिताद्योः तद्ग्रावाणः सोमसुत वायो भुवस्तदश्विनासेनोता विस्म्यायो वाम तमेशानं जगतस्तस्थो कस्माति जिन्नमवसे होमहे वायं पोखान जथा वेदसामसद्विदे रक्षिताप योरादब्धः स्वस्ताये स्वस्ति न इन्द्र युद्धस्रवाः स्वस्ति नः पोखा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति न बृहस्पति ददातु प्रेखद स्वाहा। मातरः शुभञ्जाभानो वेदते खोजगमायः अग्निर्जिह्वा मानवः सूरचक्षस विश्वेन देवा अवसागमन् भद्रं श्रेयाम देवा भद्रं पश्येमाक्षभिजयत्राः तिरैराङ्गैकस्तवागुंसस्तान दिव्यासेमहि देवहितं शतमिन्न शरदो अन्ति देव चतुरानस्यराजरसन्तनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यानि लिखतायुर्गन्तोः आदितिर्द्यौरादितिरन्तरिक्षमदिति माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्च जना अदितिर्जातमदितिर्जानित्वम्। ओम स्वस्ति ओम स्वस्ति ओम स्वस्ति ओम स्वस्ति। ओम सूर्य सोमजमकाल संधे भूतानः क्षपा पवनो दिक्पतिर्भूमिराकाशं गजरामर लम्बं शासनहस्ताय कल्पद्यामि असन्निधे स्वयमारम्भ शुभाय भवतो अस्मिन् कर्मणि निर्विघ्नमस्तु। साक्ष पुनातो विष्णु विष्णुर्नमद्य विष्णुरग्रय पवर्तम मानस्य दोषि ब्रह्मणन्हि द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे जम्बोद्वीपे भूर्लोके भारतवर्षे भरतखण्डे आर्यावर्तैक देशान्तर्गते बङ्गप्रदेशे गंगा कालिका क्षेत्रे गंगा यमुनाया पूर्वदिक भागे कलिकता महानगरे अस्मिन् स्थाने मासानां मासोत्तमे मासि पुण्य पवित्रे शुभे अमावस्यायां तिथौ गोयल गोत्रतपन्योऽहम् आशुतोष कात्याल गोत्रतपन्योऽहम् संजय गोयल। देवोदासस्य शाण्डिल्य गोत्रस्य धनंजय तिवारी देवोदासस्य विष्णुर्विष्णुर्विष्णु श्री विष्णुर्महाभगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य दोस्त्री ब्रह्मणन्ने द्वितीय परार्धे श्री श्वेत वराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथम चरणे जम्बोद्वीपे भूर्लोके भारतवर्षे भरतखण्डे आर्यावर्तैकदेशान्तर्गते बंग प्रदेशे बंग कालिका क्षेत्रे गंगा यमुनायां पश्चिम भागे हावड़ा नगर स्थितेषु अस्मिन् दश महाविद्या मंदिर प्रांगणे अस्मिन् स्थाने मासानां मासोत्तमे मासे पुण्य पवित्रे शुभे चैत्रे मासि शुभे कृष्णे पक्षे शुभे अमावस्यायां तिथौ गोयल गोत्रोत्पन्नोऽहम् आशुतोष कात्याल देवदासस्य एतत् सवस्त्र स उपकरण एतत् पूजा सामग्री द्रव्यम यथाशक्ति आदि दैविक आदि भौतिक आध्यात्मिक त्रिविध तापोलाभनार्थे गोयल गोत्रोत्पन्नोऽहम् संजय गोयल देवदासस्य सदापत्य सर्वजन हित कामनार्थे एतत् उपकरण द्रव्य नाम एतद् वस्त्र उपवस्त्रं च एतद् शृंगारादि यथा मन्त्रै पुष्पै यथा उपचारै पूजादिषु एतद् आदिदैविक आदिभौतिक आध्यात्मिक त्रिविध तापोलाभनय एतद् शाण्डिल्य गोत्रोत्पन्नोऽहम् धनंजय तिवारी देवोदासस्य सदारा प्रत्य सर्वजन हित कामनार्थे परिवार सुख लाभनार्थे विद्या बुद्धि लाभनार्थे एतद् ऐश्वर्य श्रीवृद्धि कामनार्थे एतद् वस्त्र उपवस्त्रं च एतद् उपचारै पूजादिषु शृंगार पूजादिषु कर्माणि एतद् शिवगोत्रोत्पन्नोऽहं भार्गवनाथ देव शर्मा एतत् सदारा प्रत्य एतद् वस्त्र उपवस्त्रं च नैवेद्यं शृंगारादि पूजादिषु पूजा कर्मण एतत् आदिदैविक आदिभौतिक आध्यात्मिक त्रिविध तापो लाभनय अप्राप्त विद्या प्राप्त्यर्थं प्राप्त विद्या चिरकाल संरक्षणार्थं अप्राप्त लक्ष्मी प्राप्त्यर्थं प्राप्त लक्ष्मी चिरकाल संरक्षणार्थं रोगादि झटित्योनाशनार्थे परिवार सुख लाभनार्थे नम विजय कामनार्थे एतत् श्री श्री दश महाविद्या मंदिर प्रांगणे श्री श्री शिव सहित नम दक्षिणा कालिका प्रीति काम पूजादिषु होम जप तर्पण विसिंचन कर्माहं करिष्यामि। दोरामोदयति दैवान्तादशतस्य तथैवैति दोराङ्गमाञ्ज्योतिषा ज्योतिरेकान्तमे मनः शिवसङ्कल्पमस्तु। ॐ सङ्कल्पितार्थ सिद्धान्त सिद्धा सन्तु मनोरथ शत्रूणां विनाशास्तु मित्राणां उदयाय च अयमारम्भः शुभाय भवतु। अस्मिन् कर्मणि निर्विघ्नमस्तु अयक्षणं शुभक्षणं भवतु। विष्णुराज्ञया प्रवर्तमानस्य अद्य द्वितीय परार्धे श्वेत वराह कल्पे वैवस्वते मनुमन्। ॐ विष्णुर्विष्णुर्विष्णु श्री विष्णुर्महाभगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य अद्यस्ति ब्रह्मणन्ये। द्वितीय परार्धे श्री श्वेत वराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भूर्लोके भारतवर्षे भरतखंडे आर्यावर्तैकदेशान्तर्गते बंगप्रदेशे बंगकालिका क्षेत्रे गंगा यमुनायां पश्चिम भागे हावड़ा नगर स्थितेषु दश महाविद्या मंदिर प्रांगणे अस्मिन् स्थाने मासानां मासोत्तमे मासि पुण्य पवित्रे शुभे चैत्रे मासि शुभे कृष्णे पक्षे शुभे अमावस्यायां तिथौ गोयलगत्रतपण्योः आशुतोष काट्याल देवदासस्य गोयल गोत्रतपण्योः संजय गोयल देवदासस्य गोयल गोत्रतपण्योः राघव गोयल देवदासस्य गोयल गोत्र निषिद गोयल देवदासस्य गोयल गोत्रतपण्योः मंजुरानी गोयल देवीदासी गोयल गोत्रत्पन्नोह बृजमोहन गोयल देवदासस्य गोयल गोत्रत्पन्नोह सुनीता गोयल देवीदासी सांडिल्य गोत्रत्पन्नोह धनंजय तिवारी देवदासस्य सांडिल्य गोत्रत्पन्नोह तिभरा तिवारी देवीदासी शिव गोत्रत्पन्नोह भार्गवनाथ देवदासस्य भरद्वाज गोत्रत्पन्नोह स्मृति स्मृदा सामन्तरे एतत् काश्यप गोत्र गावे एतत् सदारा प्रत्य काश्यप गोत्रः निमेष अध्वांकराज देवदासः काश्यप गोत्रत्पन्नोह अभिषेक दीक्षित देवदासस्य काश्यप गोत्रत्पन्नोह शिल्पी कुशवाह देवीदासी काश्यप गोत्रत्पन्नोह शिल्पी कुशवाह देवीदासी काश्यप गोत्रत्पन्नोह राजित नायर देवदासस्य काश्यप गोत्रत्पन्नोह सौम्या नायर देवदासस्य काश्यप गोत्रत्पन्नोह अनन्या भार्षणे देवदासी काश्यप गोत्रत्पन्नोह अतुश्री भार्षणे देवीदासी काश्यप गोत्रत्पन्नोह उलगा भार्षणी देवीदासी काश्यप गोत्रत्पन्नोह अशोक कुमार देवदासस्य काश्यप गोत्रत्पन्नोह कमलेश भार्षणे देवदासस्य काश्यप गोत्रत्पन्नोह आनंद कुमार देवदासस्य भरद्वाज गोत्रत्पन्नोह संपत कुमार भरद्वाज गोत्रः वैष्णवी देवीदासी भरद्वाज गोत्रत्पन्नोह ऋग्वेद आचार्य देव शर्मा भरद्वाज गोत्र नाच्या देवी भरद्वाज गोत्र रथन्याम्ना गोत्रः उत्पन्नोऽहं काश्यप गोत्रत्पन्नोऽहं विनोद दिवाकर देवदासस्य काश्यप गोत्रत्पन्नोऽहं युवराज प्रधान देवदासस्य काश्यप गोत्रत्पन्नोऽहं जयराज प्रधान देवदासस्य काश्यप गोत्रत्पन्नोऽहं धलकुमार प्रधान देवदासस्य काश्यप गोत्रत्पन्नोऽहं खलकुमार प्रधान दासस्य काश्यप गोत्र नाम कुमारी देवी दासी काश्यप गोत्रा श्रीदिशा देवी दासी वात्स गोत्रोत्पन्नोऽहं उरुलराज देव दासस्य वात्स गोत्रा अनिता देवीदासी वात्स गोत्रोत्पन्नोऽहम् आनंद देवदास वात्स गोत्रा लीना देवीदासी काश्यप गोत्रोत्पन्नोऽहम् दीपेश कुमार राजेशचंद्र प्याटिल देव दासस्य भरद्वाज गोत्रोत्पन्नोऽहम् पंकज प्यारिक देव दासस्य काश्यप गोत्रोत्पन्नोऽहम् नयन कुमार दिनेशचंद्र प्याटिल देव दासस्य काश्यप गोत्रोत्पन्नोऽहम् माही नयन कुमार प्याटिल देव एतत् काश्यप गोत्रोत्पन्नोऽहम् जस्मिना नयन कुमार टाटल देवीदासी काश्यप गोत्रोत्पन्नोऽहम् हिमनीश नयन कुमार प्याटिल गंगाधारा गोत्रोत्पन्नोऽहम् शिव राहुल पाल्लाटी देव दासस्य भाषिता देव दासोत्पन्नोऽहम् भाषिता गोत्रोत्पन्नोऽहम् कोटा अमकार देव भाषिता गोत्रोत्पन्नोऽहम् क्षिपणा सुमाथि देवीदासी भाषिता देवोत्पन्नो भाषिता गोत्रोत्पन्नोऽहम् कोटारोहित भाषिता देवोत्पन्नो भरद्वाज भाषिता गोत्रोत्पन्नोऽहम् कोटा मुकुंद राव देव भाषिता देव गोत्रोत्पन्नोऽहम् कोटा राधा कुमारी देवी भाषिता गोत्रोत्पन्नोऽहम् कोटा अनिल चंद्र पुनीथा काश्यप गोत्रोत्पन्नोऽहम् मंजुनाथ एडी देव एतत् गोत्रोत्पन्नोऽहम् काश्यप गोत्रोत्पन्नोऽहम् पवन इंद्र कुमार देवदासस्य काश्यप गोत्रोत्पन्नोऽहम् इंद्र कुमार हिजे काश्यप गोत्रोत्पन्नोऽहम् पवन इंद्र कुमार काश्यप गोत्रोत्पन्नोऽहम् पृथ्वीराज वात्स गोत्रोत्पन्नोऽहम् किंशुक चक्रवर्ती देव शर्मा वात्स गोत्रोत्पन्नोऽहम् किशालय चक्रवर्ती वात्स गोत्रोत्पन्नोऽहम् निवेदिता चक्रवर्ती देवी शाण्डिल्या गोत्रोत्पन्नोऽहम् धर्मकृति कुमार शाण्डिल्या गोत्रोत्पन्नोऽहम् प्रिया सिंह देवीदासी वात्स गोत्रोत्पन्नोऽहम् प्रवीणा गोपालकृष्ण देवो वात्स गोत्रोत्पन्नोऽहम् प्रवीणा चांद रूपा भाट एतत् वात्स गोत्रोत्पन्नोऽहम् देवानंद जी भाट वात्स गोत्रोत्पन्नोऽहम् अभिषेक जी भाट काश्यप गोत्रोत्पन्नोऽहम् चिंतन रामचंद्र पारेख काश्यप गोत्रोत्पन्नोऽहम् उरभि चिंतन पारेख काश्यप गोत्रोत्पन्नोऽहम् नूतनवेन रामचंद्र पारेख शाण्डिल्या गोत्रोत्पन्नोऽहम् मुकेश कुमार तिवारी देवो शर्मा भरद्वाज गोत्रोत्पन्नोऽहम् सौरभधर दुबे देव शर्मा भरद्वाज गोत्रोत्पन्नोऽहम् स्वप्नील धर दुबे भरद्वाज गोत्रोत्पन्नोऽहम् सीमाधर दुबे देवी रेणुल्या गोत्रोत्पन्नोऽहम् शानजाना रेड्डी तुनमाला रेणमुला गोत्रोत्पन्नोऽहम् श्रीनिवास रेड्डी तुम्मला रेणुला गोत्रोत्पन्नोऽहम् सुजाना रेड्डी। तुन्मल्ला एधुनुल्या गोत्रोत्पन्योऽहं स्नेहा देवी रेड्डी एधुनुल्या गोत्रोत्पन्योऽहं उतेज देवी रेड्डी एधुनुल्या गोत्रोत्पन्योऽहं आर्य देवी रेड्डी माल्यभार गोत्रोत्पन्योऽहं मेघवर्षिणी श्रेष्ठी पाल ऋष्वि गोत्रोत्पन्योऽहं विभि कार्तिकेयन काश्यप गोत्रोत्पन्योऽहं सतीश कुमार शंकर पुजारी काश्यप गोत्रोत्पन्योऽहं नित्यानंद शंकर पुजारी काश्यप गोत्रोत्पन्योऽहं शंकर रामप्पा पुजारी काश्यप गोत्रोत्पन्योऽहं मोहिनी शंकर पुजारी काश्यप गोत्रोत्पन्योऽहं निर्मला दिनेश खनसे काश्यप गोत्रोत्पन्योऽहं भारती कानन रामकृष्णन वशिष्ठ गोत्रोत्पन्योऽहं अभिनव तिवारी देव शर्मा गौतमसा गोत्रोत्पन्योऽहं दाभुलुरी श्रीनाथ राव गौतमसा गोत्रोत्पन्योऽहं दाभुलुरी जयाप्रदा गौतमसा गोत्रोत्पन्योऽहं दाभुलुरी शिवप्रसाद कुशल काश्यप गोत्रोत्पन्योऽहं वरुण चिन्वर विष्णु गोत्रोत्पन्योऽहं विनोद कुमार गुरुप्रसाद अयोध्यावासी सुनार काश्यप गोत्रोत्पन्योऽहं सुनार देव दासस्य काश्यप गोत्रोत्पन्योऽहं निशांत रंजन वर्मा काउंडिल्य गोत्रोत्पन्योऽहं काउंडिल्यनी गोत्रोत्पन्योऽहं आयगरी वीरेश्वर शर्मा काउंडिली गोत्रोत्पन्योऽहं आयगरी विजया दुर्गा वशिष्ठ गोत्रोत्पन्योऽहं नचिकेत मासुरकर काश्यप गोत्रोत्पन्योऽहं प्रसाद सिद्धार मापा करणी काश्यप गोत्रोत्पन्योऽहं रूपा शिवप्पा शिमिकेरी काश्यप गोत्रोत्पन्योऽहं अर्णव करणी काश्यप गोत्रोत्पन्योऽहं अभिनव करणी काश्यप गोत्रोत्पन्योऽहं सिद्धार मापा करणी काश्यप गोत्रोत्पन्योऽहं शकुन्तला देवी गौतमसा गोत्रोत्पन्योऽहं दाभुलुरी श्रीनाथ राव काश्यप गोत्रोत्पन्योऽहं त्रिना हेमराजानी शाली गोत्रोत्पन्योऽहं बीएस हेमागिरी शाली गोत्रोत्पन्योऽहं पवित्रा शाली गोत्रोत्पन्योऽहं जसविथ रेड्डी शाली गोत्रोत्पन्योऽहं साधन रेड्डी शाली गोत्रोत्पन्योऽहं बी सुब्रमण्यम रेड्डी शाली गोत्रोत्पन्योऽहं बी शशिकला गोत्रोत्पन्योऽहं काश्यप रासाचंद्र किरण नायक गोच्ची गोत्रोत्पन्योऽहं हरियाण चंद्र किरण नायक गोच्ची गोत्रोत्पन्योऽहं चंद्र किरण मोहन दास नायक काश्यप गोत्रोत्पन्योऽहं ललिता बल्लार रघुवंशी गोत्रोत्पन्योऽहं विष्णुराज काश्यप गोत्रोत्पन्योऽहं अनिश लाइकार काश्यप गोत्रोत्पन्योऽहं आनशूल लाइकार गोत्रोत्पन्योऽहं काश्यप गोत्रोत्पन्योऽहं अर्जुन लाइकार गौतम गोत्रोत्पन्योऽहं मौमिता मोहंती देवी भरद्वाज गोत्रोत्पन्योऽहं प्रभात कुमार माहातो भार्गव गोत्रोत्पन्योऽहं मुकुंदसूरी भार्गव गोत्रोत्पन्योऽहं रमासूरी भार्गव गोत्रोत्पन्योऽहं जशसूरी। भार्गव गोत्रोत्पन्नोऽहम् अनुजासुरी भार्गव गोत्रोत्पन्नोऽहम् प्रणवसुरी भार्गव गोत्रोत्पन्नोऽहम् आराधनासुरी विश्वामित्र गोत्रोत्पन्नोऽहम् डॉक्टर सन्दीप कुमार मित्र देव शर्मा विश्वामित्र गोत्रोत्पन्नोऽहम् लक्ष्मी मित्र देवी विश्वामित्र गोत्रोत्पन्नोऽहम् समर कुमार मित्र देव शर्मा विश्वामित्र गोत्र रत्ना मित्र देवी विश्वामित्र गोत्र रीना मित्र देवी सौकालीन गोत्र आयुष्मान घोष दास गौतम गोत्रोत्पन्नोऽहम् सन्दीप शर्मा देवदास गौतम गोत्रोत्पन्नोऽहम् दीपक कुमार प्याटेल देवदास गौतम गोत्रोत्पन्नोऽहम् शिखा प्याटेल देवीदासी गौतम गोत्रोत्पन्नोऽहम् कोहिनूर प्याटेल देवी गौतम गोत्रोत्पन्नोऽहम् रोहिणीबाई पाटेल गौतम गोत्रोत्पन्नोऽहम् तन्मय बोस गौतम गोत्रोत्पन्नोऽहम् सुपर्णा बसु भरद्वाज गोत्रोत्पन्नोऽहम् सुमन मिश्र देव शर्मा भरद्वाज गोत्रोत्पन्नोऽहम् सन्तोषजी मिश्र देवदास देव शर्मा काश्यप गोत्रोत्पन्नोऽहम् मंगेश प्रकाश चौधरी काश्यप गोत्रोत्पन्नोऽहम् भूषण प्रकाश चौधरी काश्यप गोत्रोत्पन्नोऽहम् प्रकाश बलिराम चौधरी काश्यप गोत्रोत्पन्नोऽहम् विद्या प्रकाश चौधरी काश्यप गोत्रोत्पन्नोऽहम् कोमल मंगेश चौधरी काश्यप गोत्रोत्पन्नोऽहम् नागेश बलिराम चौधरी काश्यप गोत्रोत्पन्नोऽहम् जगदीश आयना काश्यप गोत्रोत्पन्नोऽहम् विनीत कुमार काश्यप गोत्र उत्तरा भाद्रपद नक्षत्र एतत् जन्म राशि स्थित संजीव काटरमाल काश्यप गोत्र उत्तराषाढा नक्षत्र जनित एतत् विशेष ज्योति साहनी बातस्य गोत्रोत्पन्नोऽहम् विदिशा लाहिड़ी चक्रवर्ती देवी बात्स गोत्रोत्पन्नोऽहम् अन्वेषा चक्रवर्ती देवी बातस्य बात्स गोत्रोत्पन्नोऽहम् ध्रुवलाही चक्रवर्ती बात्स गोत्रोत्पन्नोऽहम् कौशिक चक्रवर्ती देव शर्मा एतत् भरद्वाज गोत्र अश्विनी नक्षत्र मेष राशि स्थित सत्यनारायण देवदास काश्यप गोत्रोत्पन्नोऽहम् विवेक राय नानचाल काश्यप गोत्रोत्पन्नोऽहम् विकास राय नांचल काश्यप गोत्रोत्पन्नोऽहम् स्वाति नांचवल काश्यप गोत्रोत्पन्नोऽहम् रिहान राय नांचवल काश्यप गोत्रोत्पन्नोऽहम् रुद्र राय नांचल काश्यप गोत्रोत्पन्नोऽहम् पलिन राय नांचल पाला गोबुला गोत्रोत्पन्नोऽहम् पथुगांती दुर्गा रेड्डी निशिता त्रिशंक विवंश पाला गोबुला गोत्रोत्पन्नोऽहम् पथुगांती त्रिशंक विवंशः नागेश्वर गोत्रोत्पन्नोऽहम् श्रीरामुडु रेड्डी समवान गोत्रोत्पन्नोऽहम् अमृतलाल खान्देदिया नागेश्वर गोत्रोत्पन्नोऽहम् अर्णव रेड्डी नागेश्वर गोत्र हेमंत रेड्डी नागेश्वर गोत्र केतमा रेड्डी नागेश्वर गोत्र जयंती रेड्डी नागेश्वर गोत्र युधिष्ठिर रेड्डी डुमुरिया गोत्रोत्पन्नोऽहम् तन्मय माहातो मेष राशि अश्विनी नक्षत्र तन्मया माहातो डुमुरिया गोत्रोत्पन्नोऽहम् मंजू माहातो डुमुरिया गोत्रोत्पन्नोऽहम् मृगांको माहातो आत्रेया गोत्रोत्पन्नोऽहम् रोहिणी पी। एतत् काश्यपगोत्रोत्पन्नोऽहं हेमल बलवंत भाई काहार काश्यपगोत्रोत्पन्नोऽहं देवाशिष मंडल काश्यपगोत्रोत्पन्नोऽहं नीलो मदनवाला गोत्रोत्पन्नोऽहं काश्यपम दीपक निषाद गोत्रम सदारा प्रत्य सर्वजन हित कामनार्थे परिवार सुख लाभनार्थे विद्या बुद्धि लाभनार्थे अप्राप्त विद्या प्राप्त्यर्थम प्राप्त विद्या चिरकाल संरक्षणार्थम रोगादि जडित्य नाशनार्थे परिवार सुख लाभनार्थे नम यथायथ राशिस्थान सत्सु ग्रह गुण विशिष्टायां शुभ पुण्यतिथौ नम यथायथ राशिस्थित नम एतत् संकल्पकृत नामोच्चारण कर्मकृत सर्वजन हित कामनार्थे एतत् कर्मांगीभूत होम कर्मण नम अप्राप्त विद्या प्राप्त्यर्थम प्राप्त विद्या चिरकाल संरक्षणार्थम रोगादि जटित्य नाशनार्थे परिवार सुख लाभनार्थे राज विजय समृद्धि लाभनार्थे एतत् दश महाविद्याया मंदिर प्रांगणे नम एतत् श्री गणेशादि नाना देवता पूजा सहित नम एतत् शिव सहित श्री दश महाविद्या पूजा कर्मांगीभूत होम कर्म चाहम करिष्यामि। ओम एतस्मै संकल्प सूक्ताय नमः, एतस्मै संकल्प सूक्ताय नमः, एतस्मै संकल्प सूक्ताय नमः। हरे ओम जागतो दोरमदयति दैवान्तानुसतस्य तथैवैति दोराङ्गमत् ज्योतिखान् ज्योतिरेकन्तन् मे मनः शिव संकल्पमस्तु सूक्ताय नमः। संकल्पितार्थ सिद्धांतो सिद्धा संतो मनोरथ शत्रूणां बुद्धिनाशस्तो मित्राणामुदयाय च अयमारम्भः शुभाय भवतो अस्मिन् कर्मणि निर्विघ्नमस्तु अयक्षणं शुभक्षणं भवतु। ओम समुखश्चैकदन्तस्य कपिलो गजकर्णक लम्बोदरस्य विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्ष बालचन्द्र गजानन द्वादशैतानि नामानि जपने शृणुयादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नप्रशान्तये। ईप्सितार्थसिद्ध्यर्थं पूजितो जस्रासुरैः विघ्नहरः तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी। सर्वकार्येषु नास्ति तेषां मङ्गलम् जेषां हृदस्थ भगवान् मङ्गलायतन। ॐ तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते ऋजुगां स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय जेषामिन्दिवरस्याम हृदयस्थ जनार्दन। यत्र योगेश्वर कृष्ण यत्र पार्थ धनुर्धर तत्र श्री विजयो भूति ध्रुवानीति। अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्यं वियुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि स्मरणं हरि। सर्वेषारम्भकार्येषु त्रयस्ति भुवनेश्वर। देवादिशान्तु न सिद्धिं ब्रह्मेशानो विश्वेशां माधवं दण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिकां वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ कुरु मे देव सर्वकार्येषु सर्वदा तं विघ्न विष्णु महेश्वर सरस्वती प्रणम्यादौ सर्वकार्यार्थ सिद्धये तं विघ्न सत्रदलने ते च सुन्दरेति भक्ता प्रियेति सुखदे ते फलप्रदेति विद्या दहेत्रगहरेति चरे स्तुवन्ति तेभ्यो गणेश वरदो भवनित्यमेव देवी पपर्णाति हरे प्रसीद प्रसीद मातो जगदखिलस्य प्रसीद विश्वेश्वरि पाहि विश्व कामेश्वरी देवी चराचरस्य अनेन पूजने कर्म जह्नुर्नाम कृतं कृतं तेन सर्वेण सर्वात्मा प्रसन्नस्तु सदा मम। सनिधत्तय सनिरुद्धमत्राधिष्ठानं कुरुता मम पूजां गृह्णीत। देवताय नमः नमः नैवेद्यं देवताभ्यो नमः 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 नमः। पादासंभूतादिभ्यो नमः पाद्योदकंभूतादिभ्यो नमः पादान्तरे गन्धपुष्पंभूतादिभ्यो नमः। मासवक्तवले नमः भावे तस्मै मासवक्तवले नमः भावे तस्मै मासवक्तवले नमः इति गन्धपुष्पे तस्मै मासवक्तवले नमः इति गन्धपुष्पे तदधिपतये देवाय श्री विष्णवे नमः सम्प्रदानाय भूतादिभ्यो नमः। ओम भूता प्रेत पिशाचस्य जीवसन्तत्त भूतले ते गृह्णान्तु मया दत्ता बलिसा प्रसादिता पूजिता गन्धपुष्पाद्यै बलिर्दास्तदा देशादिश्रमिनिश्रित्यां पूजां पश्यन्तु मत्कृतां फटं फट भविष्यस्तुता जे भूता विघ्नकर्तारं ते न सन्तु शिवाज्ञया अवक्रमन्त भूतानि पिशाचा सर्वदो दिशा रोदेन पूजां कर्मं समारभे सर्वं विघ्नोत्स्यामि भौमं विघ्नोत्स्यामि अन्तरिक्षगामुत्स्यामि श्रवणघातत्रयेण भौमं सुदृद्यामणि वज्रिणि हुं फट् रक्ष रक्ष हुं फट् स्वाहा हुं फट् स्वाहा ओम रक्ष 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 हुं फट् स्वाहा ओम रक्ष रक्ष हुं फट् स्वाहा। ओम अस्य श्री मातृका मन्त्रस्य ब्रह्मऋषि गायत्री छन्दा मातृका देवता नमः मुखे गायत्री छन्दसे नमः हृदय मातृका सरस्वती देवताय नमः गुज्जे हलेभ्यो बीजेभ्यो नमः पादय सर्वेभ्यो शक्तिभ्यो नमः सर्वांग अव्यक्ताय तिलकाय नमः तुलसे स्वाहा शिवाय वसत् कवचाय होमं नेत्रत्रयाय वसरा कदपिष्टाभ्यामस्त्राय फट इंगलतभ्यां स्वाहा मध्वाभ्यां वसैकाभ्यां ओं कनिष्ठाभ्यवसा फट ओम ब्रह्मानन्दं वसुपदां केवलां ज्ञानमूर्तिं दन्दातीतां कौरसदिशां तत्तमस्यादिरक्षाम् एकां नित्यां विमलवचलां सर्वादि साक्षिभूतां भावातीतां त्रिगुणरहितां सद्गुरुं तां नमामि। ज्ञानपुष्पं श्रीगुरवे नमः पादे पद्मं श्रीगुरवे नमः हस्ते अर्घं श्रीगुरवे नमः नमः सर्वांगे स्नानजलं श्रीगुरवे नमः ये सगन्ध श्रीगुरवे नमः एतत् पुष्पं श्रीगुरवे नमः श्रीगुरवे नमः सोपवन फलोपकरणैवेद्यं निवेदयामि श्रीगुरवे नमः। गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। स्थापकाय धर्मस्य सर्वधर्म स्वरूपिणे अवतार वरिष्ठाय श्री रामकृष्ण ते नमः। ओम हवामहे प्रियानन्त्वा प्रियवति गो हवामहे निधीनान्त्वा निधिपति गो हवामहे बसो मम आहमजानि गर्भधमातमजासि गर्भधाम्म ज्ञानपुष्पम्। ओम ध्यानं पुष्पं गणेशाय नमः। गजेन्द्रवदनां लम्बोदरां सुन्दरां पश्यान्दरपदगन्धलुब्धमधुपाभ्यालोलगण्डोस्तरां पन्ताघातविदारितार्हृदय सिन्दूरशोभाकरां वन्दे शैलसुतासुतां गणपतिं सिद्धिप्रदां कामदां। ॐ दां गणपतये नमः। गन्धं गणपतये नमः। पुष्पं गणपतये नमः। धूपं गणपतये नमः। दीपं गणपतये नमः। स्तोपाणफलं निवेदयामि। ॐ गां गणपतये नमः। ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकल यजगद्धिताय नागाननाय सुतिजज्ञ विभूषिताय गौरीसुताय गणना नमो नमस्ते भगतार्तिना सनपराय गणेश्वराय सर्वेश्वराय शुभदाय सुरेश्वराय विद्याधराय विकट यच वामनाय भगता प्रसन्न वरदाय नमो नमस्ते। नरयसा वर्तमानो निवेशयन्नमितान्मतञ्च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन्। श्री सूर्याय नमः। सर्वशेषगुणैक सिन्धुं भानु समस्तगदामधिपां भजामि। पद्मद्वया भयवरन्धतां कराब्जै माणिक्यमौलिमरुणाङ्गुरुचिं त्रिनेत्रं ध्यानपुष्पं श्री सूर्याय नमः। ईशगन्ध श्री सूर्याय नमः। एतत् पुष्पं श्री सूर्याय नमः। एषौ धूपदीपौ श्री सूर्याय नमः। सोपकर्ण फलोपकर्ण नैवेद्यं निवेदयामि श्री सूर्याय नमः। जवा कुसुम शङ्काशङ्काश्यपेयं महाद्युतिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरः। सुधाराभं केतन समद्भुवां नमामि। ॐ सहस्रशीर्षा रेखापुरोगः सहस्राक्षः सहस्रपातो सभूमिगो सर्वदश्रुत्वात् दृष्टदशाङ्गुलाम्। ॐ सन्ताकारं भुजगशयनं पद्मनाभं विश्वाधारं गगनसदृशां मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ विष्णवे नारायणाय नमः। एष गन्ध एतत् पुष्पं विष्णवे नारायणाय नमः। एषो धूपदीपो विष्णवे नारायणाय नमः। सोपगणामरणविद्यं विष्णवे नारायणाय नमः। ॐ नमो ब्रह्मण्यदेवाय गोब्राह्मण जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। तमेव माता च पिता तमेव तमेव बन्धु च सखा तमेव तमेव विद्या द्रविणां तमेव तमेव सर्वं मम देव देव। गोविन्द गोविन्द मुकुन्द कृष्ण गोविन्द गोविन्द दरदाण्डपाणि गोविन्द दामोदर माधवेति मुरारे मधुकैटभारे गोपाल गोविन्द मुकुन्द कृष्ण जोगेश नारायण कृष्ण विष्णु निराशयं मां जगदीश रक्ष। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ ध्याये नित्यं महेशं चारुचन्द्रावतंसं रत्नाकल्पोजलङ्गं परशुकबलाभीतिहस्तं प्रसन्नं पद्मासीनं समन्तास्तुतवरणी जगदीं वसानं विश्वद्धं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं ध्यानपुष्पं शिवाय नमः। पादे पद्मं शिवाय नमः। हस्ते अर्घं शिवाय नमः। मुखे आजुर शिवाय नमः। सर्वांगे श्रेय शिवाय नमः। पुराचूर्ण नमः शिवाय नमः। एष गन्ध नमः शिवाय नमः। एतत् पुष्प नमः शिवाय नमः। एषौ धूपदीपो नमः शिवाय नमः। सोपकर्ण फलोपकर्ण विद्यं निवेदयामि। ॐ नमः शिवाय नमः। ॐ शिवाय सन्ताय कारणत् जयामि तत्मानं तं गतिं परमेश्वर महादेव महात्मानं महायोग महापापहरं देवामकाराय नमो नमः। ॐ नमः शिवाय नमः। नासं प्रमथ गणेशं नमः। ॐ रत्नैः कल्पितभासनं हिमजनैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदं मोदाङ्कितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डजलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं च मरयोरुगं व्यजनकं चादरसकं निर्मलं वीणा भेरिमृदङ्गकाहलकला गीतं च नित्यं तथा साष्टाङ्गं प्रणति स्तुतिर्बहुविधा एतत् समस्तं संकल्पेन समर्पितं तव विभो पूजा गृहाण प्रभो। आत्मा त्वं गिरिजामति सहचरा प्राणा शरीरं गिहा पूजाति विषयो प्रभो करचना निद्रा समाधि स्थिति संचारः पदयो पदक्षिण विधि स्तोत्राणि सर्वागिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधना। सौराष्ट्रे श्रवणाथं च श्रीशैले मल्लिकार्जुन उज्जयिन्यां महाकालम् ओङ्कारममलेश्वरम् परल्यां वैद्यनाथं च डाकिन्या भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमी तटे हिमालये तु केदारं कुसुमे सञ्च शिवालये एतानि लिङ्गानि स्वयं प्रातो पठेन्नर सप्तजन्मकृतं पापं स्मरणेन विनश्यति। वन्दे देव उमापतिं सुरगुरं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवर्णिनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। ओम अम्बे अम्बिके बालिके नमानयतिकसमः सदस्वः सुभद्रिकां कम्पीलवासिनीं मां कालाभ्रवाङ्कराक्षैर्कुतभयदां मौलिमध्ये शङ्खं चक्रं दिवानं त्रिशिवकरैर्दुवहन्तीं त्रिनेत्रां सिंहस्कन्धादिदूढां त्रिभुवनमखिलां तेजसा पुरयन्तीं ध्याये दुर्गां व्याख्यां त्रिदशपरिमितां सेवितां सिद्धिकामयीं ज्ञान पुष्पं दुर्गा वै नमः। ओम गंधं दुर्गाय नमः, पुष्पं दुर्गा वै नमः, धूपं दुर्गाय नमः, दीपं दुर्गाय नमः, सूपगणामणिविद्धं ओम दुर्गा वै नमः। सर्वमंगल मंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते। ओम दुर्गा वै नमः। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्यो त्राहि देवी दुर्गे देवी नमोस्तुते। ओम दुर्गा वै नमः। सुकृतिनां भवनेश्वलक्ष्मी पापात्मनां कृतधियां हृदये सबुद्धि श्रद्धा सतां कुलजनां प्रभवस्य राज्यातां त्वां नतास्म परिपालय देवी विश्वम्। नाते हरे प्रसीद प्रसीद मातो जगदोऽखिलस्य प्रसीद विश्वे स्वरि पाहि विश्वं तमेश्वरी देवी चराचरस्य अनेन पूजने कर्म जन्नुर्नाम कृतं कृतं तेन सर्वेण सर्वात्मा वसन्नस्तु सदा मम। ओम आदरशक्तये नमः, भगीरथये नमः, कूर्माय नमः, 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 वेदिकाय नमः, मौलिपीठ। नमः नमः वैराग्याय नमः आय नमः ताय नमः अर्कमण्डलाय नमः सकलात्मने सममण्डलाय सरसकलात्मने नमः संसत्ते नमः रसे नमः तांकमसे नमः आनादवतने नमः अंधात्मने नमः पांग परमात्मने नमः मणे नमः। ओम मणिपीठाय नमः। ओम इति गन्धपुष्पे देवेभ्यो नमः। इति गन्धपुष्पे बाहुमांसास्ति मोहनाशिभाभ्यां नमः। इति गन्धपुष्पे शवमुण्डेभ्यो नमः। इति गन्धपुष्पे चितांगार आस्तिभ्यो नमः। इति गन्धपुष्पे धर्माय नमः। इति गन्धपुष्पे ज्ञानाय नमः। इति गन्धपुष्पे वैराग्याय नमः। इति गन्धपुष्पे अनैश्वर्याय नमः। इति गन्धपुष्पे ऐश्वर्याय नमः। इति गन्धपुष्पे अधर्माय नमः। इति गन्धपुष्पे अज्ञानाय नमः। इति गन्धपुष्पे वैराग्याय नमः। इति गन्धपुष्पे अनैश्वर्याय नमः। इति गन्धपुष्पे अनन्ताय नमः। इति गन्धपुष्पे पद्माय नमः। इति गन्धपुष्पे आनन्द गन्धाय नमः। इति गन्धपुष्पे सल्विन्नलाय नमः। इति गन्धपुष्पे प्रकृतिमय पत्रेभ्यो नमः। इति गन्धपुष्पे विकारमय केसरेभ्यो नमः। इति गन्धपुष्पे तत्त्वमय कर्णिका वै नमः। ओम इति गन्धपुष्पे अर्कमण्डलाय द्वादशकलात्मने नमः। इति गन्धपुष्पे सोममण्डलाय षोडशकलात्मने नमः। इति गन्धपुष्पे वह्निमण्डलाय दशकलात्मने नमः। इति गन्धपुष्पे सत्ताय नमः रङ्गरसे नमः। इति गन्धपुष्पे तं तमसे नमः। इति गन्धपुष्पे आत्मने नमः। इति गन्धपुष्पे ओं अंतरात्मने नमः। इति गन्धपुष्पे पं परमात्मने नमः। इति गन्धपुष्पे ज्ञानात्मने ह्रीं ज्ञानात्मने नमः। ओम इति गन्धपुष्पे इच्छा वै नमः। ओम इति गन्धपुष्पे ओं ज्ञाना वै नमः। ओम इति गन्धपुष्पे क्रिया वै नमः। इति गन्धपुष्पे ओं कामिन्यै नमः। इति गन्धपुष्पे ओं कामदायिन्यै नमः। इति गन्धपुष्पे ऋत्यै नमः। इति गन्धपुष्पे ऋतिप्रिया वै नमः। इति गन्धपुष्पे आनन्दा वै नमो नमः। इति गन्धपुष्पे मनोमन्यै नमः। इति गन्धपुष्पे परा वै नमः। इति गन्धपुष्पे परा वै नमः। इति गन्धपुष्पे परापरा वै नमः। हसौ सदाशिव महाप्रेत पद्मसनाय ओं नमो कालिका वै नमः। फलापुपायस्वपिणे बृहस्पति प्रसूतास्थान मुञ्चन्त गुं हसः। ओम नमो दुर्गा देव्यै कालिका वै नमो नमः। ओम क्रीं श्रीमद्दक्षिणे कालिके देवी या गच्छ यतिष्ठ यतिष्ठ सन्निधत्त सन्निधत्त भुजाङ्गिन्नित। ओम भूरसि भोजस्य तिथिरसि विश्वधाया विश्वस्य भुवनस्य धरतीम्। ओम आजीरकलसमझत्वा विशन्ति नवः पुनरूर्जा विशन्ति नवः। जाः फलनिर्जा अफलाभुपाजस्वपिणिः बृहस्पति प्रसूतास्थान मुञ्चन्त गुंहसः। काण्डात् काण्डात् परोहन्ति परुकः परुकस्परि एवानो दुर्वे पतनुसहस्रिणसति न च। क्रीं ओं ह्रीं ओं नमः। ओं सर्वसिद्धसनंगारी सर्वदेव समन्वितम् इमं गणसमाराध्य तिष्ठदेवो गणेशः। श्रीं श्रीमद्दर्शनकालिका देवताय षडंग देवताभ्यो नमः। ओम श्रीमद्दर्शनकालिकाय देवी यागच्छ यतिष्ठ यतिष्ठ यः सन्निध्यः सन्निध्वः अत्राधिष्ठानं पूजां गृह्णीतः। ओम कालिकाय विद्महे शनवासनिधि तन्नो घोरे प्रचोदयात्। ओम ओम क्रीं सवारूढं महाभीमं घोरदष्टं हंसयुक्तं मुक्तकेशीं जराजीवं पीतन्नतपयोधरां चतुर्बाहुं संदेवीं तं देवं स्मराम्यहम्। ओम क्रीं करालवदनं घोरं मुक्तकेशीं चतुर्भुजम्। ओम कालीं करालवदनं घोरां मुक्तकेशीं चतुर्भुजम्। कालिकां दक्षिणां दिव्यां मुण्डमाला विभूषितां सद्यश्चिन्न खड्ग वामामर्धकरां भुजाम् अभयं वदं चैव दक्षिणोर्धानपाणिकां महामेघप्रभां श्यामां तथा चैव दिगम्बरीं कण्ठावसक्तमुण्डाली गलरुधिरचर्चितां। कर्णावतं शतानीतं सबजुग्म भयानकं घोरदंष्टां करालस्यां पीनोन्नतपयोधरां सबाकां करसंघातै कृतकाञ्जिं हसन्मुखी सकृदय गलद्वद्व धारा विस्मृतारणां घोररावां महारुद्रीं श्मशानालयवासिनीं बालार्कमण्डलाकारं लोचनात्र्यतान्वितां दन्तोरां दक्षिणं व्यापी मुक्तालम्बितचोर्चरां स्वरूप महादेवं हृदय परिसंस्थितां शिवाभिर्घोर रावाभिर्चतुर्दिक्षु समन्वितां महाकालीन च समं विपरीतरदातुरां सुख प्रसन्न वदनां स्मेराननरोरुहां एवं सञ्चिन्तयेत् काली धर्म कामार्थ सिद्ध्यदां। ॐ क्रीं श्रीमद् दक्षिणा कालिका वै देवता वै नमो नमः। ॐ नमो श्री श्रीमद् महाकाल भैरव सहित श्रीमद् दक्षिण कालिका वै नमः। महापद्म अवनान्तस्ते करानानन्द विग्रहे सर्वभूत हिते मात रेज्यहि परमेश्वरी एहि भगवत्तव्यं भक्तानुग्रह विग्रहे जोगिनीभ्य समं देवीं रक्षार्थं मम सर्वदा देवेशि भक्ति सुलभे परिवार समन्विते जावत्तं पूजयास्यामि तावत्तं सुस्थिरो भव। ॐ क्रीं श्री महाकाल भैरव सहित परिवार गण परिवृते श्रीमद् दक्षिणा कालिके देवी या गच्छ यह तिष्ठ यह सन्निधेहि यह सन्निरुद्धस्य मत्राधिष्ठानं कुरुत म पूजां गृह्णीत। ॐ क्रां हृदयाय नमः। क्रीं श्रसि स्वाहा। क्रूं शिखाय वसट्। क्रीं कवचाय हं। क्रूं नेत्रत्रयाय वसट्। क्रः पदविष्टाभ्यमस्त्राय पट। ओम एतस्मै आरजतासनाय नमः। एतस्मै रजतासनाय नमः। एतस्मै रजतासनाय नमः। इति गन्धपुष्पे तस्मै रजतासनाय नमः। इति गन्धपुष्पे तद्धिपते देवाय श्री विष्णवे नमः। सम्प्रदानाय ओम बं क्रीं श्रीमद् दक्षिणा कालिका वै नमः। ओम प्रसीद जगदान मात संसारार्णवतारिणि मया निवेदितं भक्त्या आसनं सफलं कुरु। ओम आसनं सफलं कुरु। सर्वभूतान्तरस्थावै सर्वान्तरात्मनिलये कल्पयाम्योपवेशार्थम् आसन्ते नमो नमः। ओम क्रीं श्रीमद् दक्षिणा कालिका वै एतद्रजतासनाय ओम निवेदयामि। ओम नमो श्रीमद् दक्षिणा कालिका वै देवता वै नमः। ओम श्रीमद् दक्षिणे कालिके देवी स्वागतम सुस्वागतम कुशलम ते। ओम जस्या दर्शनितस्तेव देवास्याभीष्ट सिद्धये तस्मै ते परिमासानि स्वागतम सुस्वागतम च मे। ओम क्रीं श्रीमद् दक्षिणा कालिके देवी स्वागतम सुस्वागतम ते। ओम भं एतस्मै पादोदकाय नमः। भं एतस्मै पादोदकाय नमः। भं एतस्मै पादोदकाय नमः। एते गन्धपुष्पे तस्मै पादोदकाय नमः। एते गन्धपुष्पे एतत् अधिपते देवाय श्री विष्णवे नमः। सम्प्रदानाय क्रीं कालिका वै नमः। ॐ पाद्यं गृह्णमया देवी सर्वदुःखापहारिणि तायस्य वदे देवी नमस्ते शंकर प्रिये। ॐ जत्पाद जलसंस्पर्श्यां शुद्धिमाप जगत्त्रयं तत्पादाब्जप्रोक्षार्थं पाद्यं ते कल्पयाम्यहम्। क्रीं एतत् पाद्यं श्रीमद् दक्षिणा कालिका वै देवता वै निवेदयामि। ओम एतस्मै अर्घाय नमः। भं एतस्मै अर्घाय नमः। भं एतस्मै अर्घाय नमः। इति गन्धपुष्पे तस्मै अर्घाय नमः। देवाय श्री विष्णवे नमः। सम्प्रदानाय क्रीं कालिकाय नमः। ॐ दुर्वाक्षत समायुक्तं बिल्लपत्रं तथा परं शोभनं शङ्खपात्रस्थं गृहानार्घं हरप्रिये। ॐ क्रीं एष अर्घ श्रीमद् दक्षिणा कालिका वै देवता वै स्वाहा। ओम बं एतस्मै आत्मनिरोधकाय नमः। बं एतस्मै आत्मनिरोधकाय नमः। बं एतस्मै आत्मनिरोधकाय नमः। इति गन्धपुष्पे तस्मै आत्मनिरोधकाय नमः। देवे देवाय श्री विष्णवे नमः। सम्प्रदानाय क्रीं कालिका वै नमः। ओम मन्दाकिन्यान्त जद्वारि सर्वपापहरं शुभं गृहाण आत्मनियं त्वं मया भक्त्या निवेदितम्। ओम क्रीं इदम् आत्मनिरोधकं श्रीमद् दक्षिणा कालिका वै देवता वै स्वाहा। बं एतस्मै साधारण मधुपर्काय नमः। बं एतस्मै साधारण मधुपर्काय नमः। वामे तस्मै साधन मधुपर्काय नमः इति गन्धपुष्पे तस्मै साधन मधुपर्काय नमः अधिपतये देवाय श्री विष्णवे नमः संप्रदानाय क्लीं कालिकायै नमः। ओं मधुपर्कं मया देवी ब्रह्माद्यै परिकल्पितं मया निवेदितं भक्तं गृहाण परमेश्वरी। ओं क्लीं एष मधुपर्कं श्रीमद् दक्षिणकालिकायै देवतायै स्वाहा। ओं एतस्मै वं पुरास्मृतकाय नमः वं एतस्मै पुरास्मृतकाय नमः वं एतस्मै पुरास्मृतकाय नमः इति गन्धपुष्पे तस्मै पुरास्मृतकाय नमः अधिपतये देवाय श्री विष्णवे नमः संप्रदानाय क्लीं कालिकायै नमः। ओं उच्छिष्ट मप्य शुचिर्वा यस्या स्मरणमात्रत शुद्धिमाप्नोति तस्मै ते पुनरात्मनियोगम्। ओं क्लीं इदं पुनरात्मयोगं श्रीमद् दक्षिणकालिकायै देवतायै स्वाहा। ओं वं एतस्मै गन्धोदकाय नमः वं एतस्मै गन्धोदकाय नमः वं एतस्मै गन्धोदकाय नमः इति गन्धपुष्पे वं एतस्मै गन्धोदकाय नमः अधिपतये देवाय श्री विष्णवे नमः संप्रदानाय क्लीं कालिकायै नमः। ओं स्नेहं गृहाण स्नेहेन लोकानां हितकारिणि सर्वलोकेषु शुद्ध्यात्वं ददामि स्नेहमुत्तमम्। ओं गन्धोदकै समर्पयामि श्रीमद् दक्षिणकालिकायै देवतायै निवेदयामि। वं एतस्मै स्नानियोदकाय नमः वं एतस्मै स्नानियोदकाय नमः वं एतस्मै स्नानियोदकाय नमः अधिपतये देवाय श्री विष्णवे नमः संप्रदानाय ओं क्लीं कालिकायै नमः। जलं च शीतलं स्वच्छं जलं शुद्ध मनोहरं स्नानार्थं ते मया भक्ता कल्पितं प्रतिगृह्यताम्। ओं क्लीं इदं स्नानार्थोदकं श्रीमद् दक्षिणकालिकायै देवतायै नमः। ओं क्लीं कालिकायै विद्महे श्मशानवासिन्यै धीमहि तन्नो घोरे प्रचोदयात्। ओं एतस्मै क्लीं इदं आचमनोदकं श्रीमद् दक्षिणकालिकायै देवतायै स्वाहा। ओं वं एतस्मै वस्त्राय नमः संग्रहित वस्त्राय नमः वं एतस्मै समर्पित वस्त्राय नमः इति गन्धपुष्पे तस्मै समर्पित वस्त्राय नमः अधिपतये देवाय श्री विष्णवे नमः संप्रदानाय क्लीं कालिकायै नमः। ओं बहुतन्तु समायुक्तं पट्टसूत्रा निनिर्मितं वसनं देवी सूक्ष्मन्त गृहाण परमेश्वरी। ओम इदं सोत्तरीय सोपवितं वस्त्रं श्रीमद् दक्षिणकालिकायै देवतायै निवेदयामि। ओम एतस्मै आचमनोदकाय नमः अधिपतये देवाय श्री विष्णवे नमः संप्रदानाय क्लीं कालिकायै नमः। ओं दिव्यारन्त समायुक्तं वह्निभानु समप्रभां गत्राणि शोभयिष्यन्ति अलङ्कारं सुरेश्वरी। ओम इदं आभरण द्रव्यं श्रीमद् दक्षिणकालिकायै देवतायै नमः। सिन्दूर वं एतस्मै सिन्दूरकाय नमः अधिपतये देवाय श्री विष्णवे नमः संप्रदानाय क्लीं कालिकायै नमः। ओं शिरोभूषण सिन्दूरं भर्तुरायु विवर्धनं सर्वरत्नाधिकं दिव्यं सिन्दूरं प्रतिगृह्यताम्। ओम अलक्तकाय नमः वं एतस्मै अलक्तकाय नमः अधिपतये देवाय श्री विष्णवे नमः संप्रदानाय क्लीं कालिकाय नमः। अंजनं परमं दिव्यं नेत्रणो भूषणं महत् पादार्घ्यगृहाण वरदे देवी प्रसीद वर्णार्मितम्। ओम एतत् पादयो सुवर्णं दिव्यं मलक्तकं सुमनोहरं मया निवेदितं भक्त्या स्नानं देवीं पदाम्बुजे। ओम इदं अलक्तक सिन्दूरं श्रीमद् दक्षिणकालिकायै देवतायै निवेदयामि। एष गन्ध वं एतस्मै गन्धोदकाय नमः वं एतस्मै गन्धाय नमः वं एतस्मै गन्धाय नमः अधिपतये देवाय श्री विष्णवे नमः संप्रदानाय क्लीं कालिकायै नमः। शरीरं ते न जानाति चेष्टां नैव न देवनं मया निवेदितं गन्धां प्रतिगृह्णां विलिप्यताम्। गन्ध तन्मात्रया शिष्टा जया गन्ध धराधरा परमात्म स्वरूपायै पवनं गन्धमर्पये। ओम क्लीं एष गन्ध श्रीमद् दक्षिणकालिकायै देवतायै निवेदयामि। ओम वं एतस्मै सचन्दन पुष्पेभ्यो नमः वं एतस्मै सचन्दन पुष्पेभ्यो नमः वं एतस्मै सचन्दन पुष्पेभ्यो नमः अधिपतये देवाय श्री विष्णवे नमः संप्रदानाय क्लीं कालिकायै नमः। पुष्पं मनोहरं दिव्यं सुगन्धि देवनिर्मितं आहृद्य मद्भूतमाघ्रेयं देवी दत्तं प्रगृह्यताम्। ओम क्लीं एतानि सचन्दन पुष्पाणि श्रीमद् दक्षिणकालिकायै देवतायै भूषत्। ओम वं एतस्मै बिल्लपत्रेभ्यो नमः वं एतस्मै बिल्लपत्रेभ्यो नमः वं एतस्मै बिल्लपत्रेभ्यो नमः अधिपतये देवाय श्री विष्णवे नमः संप्रदानाय क्लीं कालिकायै नमो नमः। ओम अमृतोद्भवारूढ़ शंकरस्य सदा प्रिय बिल्लपत्रं प्रयच्छामि पवित्रं ते सुरेश्वर। ओम एतत् सचन्दन बिल्लपत्रं पुष्पाञ्जलि श्रीमद् दक्षिणकालिकायै देवताय नमः। एतस्मै वं एतस्मै माल्याय नमः अधिपतये देवाय श्री विष्णवे नमः संप्रदानाय क्लीं कालिकायै नमो नमः। ओम एष धूप ओम क्लीं कालिकाय नमः एष दीप क्लीं कालिकाय नमः एतत् नैवेद्यं निवेदयामि। ओम क्लीं कालिकायै नमो नमः। ओम नमो काली काली महाकाली कालिके पापहारिणी धर्मार्थ मोक्षदे देवी नारायण नमोस्तुते। ओम काली काली महाकाली कालिके पापहारिणी। धर्मार्थ मोक्ष संपत्ति देहि देवी नमोस्तुते। एष सचन्दन बिल्लपत्र पुष्पांजलि श्रीमद् दक्षिणा कालिकाय देवताय वसत्। ओम महामाये जगन्मातम कालिके घोर दक्षिणे गृहान वन्दनं देवी नमस्ते परमेश्वरी। गृहान वन्दनं मातम सदा विजय वर्धिनी पाद पद्मं सदा वन्दे स्थानं देवी पदाम्बुजे। ओम नमो कालिकायै निवेदयामि। एते गन्धपुष्पे आभरण देवताभ्यो नमः। एते गन्धपुष्पे आभरण देवताभ्यो नमः। देवते देवाय विष्णवे नमः। संप्रदानाय ओम आभरण देवताभ्यो देवताभ्यो नमः। षडंग शक्तिभ्यो नमः। ओम ओम एते गन्धपुष्पे ओम अग्निभ्यो नमः। एते गन्धपुष्पे ईशानाय नमः। एते गन्धपुष्पे नृताय नमः। एते गन्धपुष्पे वायवे नमः। एते गन्धपुष्पे ओम नेत्राय नमः। एते गन्धपुष्पे ओम सर्वेभ्यो देवेभ्यो नमः। ओम एष गन्ध श्रीमद् दक्षिणा कालिका षडंग शक्ति पादुकां पूजयामि नमः। एतत् सचन्द्र पुष्पं धूपदीप नैवेद्यं निवेदयामि। ओम श्री पादुकां पूजयामि नमो नमः। ओम एते गन्धपुष्पे गुरुभ्यो नमः। श्री गुरुं पादुकां पूजयामि नमः। श्री गुरुं पादुकां तर्पयामि स्वाहा। ओम एते गन्धपुष्पे ओम सर्व ब्रह्म श्री पादुकां पूजयामि नमो नमः। एष गन्ध एतत् पुष्पम् एषौ धूपदीपौ नैवेद्यं निवेदयामि। ओम सिद्धौ गुरु पंक्ति श्री पादुकां तर्पयामि नमो नमः। एते गन्धपुष्पे ओम नमो सर्वदेव देवी गणेभ्यो नमः। समचार्य गन्धाग्नि पुष्पाणि समर्पयामि पूजयामि नमस्करोमि। एते गन्धपुष्पे पंचदश योगिनीभ्यो नमः। ओम एते गन्धपुष्पे कालिका वै नमः। ओम समचारार्थे गन्धाग्नि पुष्पाणि समर्पयामि पूजयामि नमस्करोमि। एते गन्धपुष्पे ओम कपालिने नमः। और एष गन्ध श्री कपालिनी दिव्यांग श्री पादुकां पूजयामि नमः। ओम ह्रीं कपालिनी दिव्यांग श्री पादुकां तर्पयामि स्वाहा। एते गन्धपुष्पे ओम कुल्याय नमः। समचारार्थे गन्धाग्नि पुष्पाणि समर्पयामि पूजयामि नमस्करोमि। एते गन्धपुष्पे कुरुकुल्याय नमः। धर्मोपचारार्थे गन्धाग्नि पुष्पाणि समर्पयामि पूजयामि नमस्करोमि। एते गन्धपुष्पे विरोधिन्यै नमः। समचारार्थे गन्धाग्नि पुष्पाणि समर्पयामि पूजयामि नमस्करोमि। एते गन्धपुष्पे विप्रचित्ताय नमः। समचारार्थे गन्धाग्नि पुष्पाणि समर्पयामि पूजयामि नमस्करोमि। एते गन्धपुष्पे श्रीमद्दुर्गा पूजाय नमः। समचारार्थे गन्धाग्नि पुष्पाणि समर्पयामि पूजयामि नमस्करोमि। एते गन्धपुष्पे सर्वेभ्यो देवेभ्यो नमः। एते गन्धपुष्पे सर्वाभ्यो देवीभ्यो नमः। एते गन्धपुष्पे ओम अष्टभैरव्येभ्यो नमः। एते गन्धपुष्पे ओम शक्तिभ्यो नमः। एते गन्धपुष्पे ओम सर्वेभ्यो देवेभ्यो नमः। एते गन्धपुष्पे सर्वाभ्यो देवीभ्यो नमो नमः। ओम नमः शिवाय नमः। ओम नागेन्द्रहाराय त्रिलोचनाय भस्मांगरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय। मंदाकिनी सलिल चंदन चर्चिताय नंदीश्वर प्रमथनाथ महेश्वराय मंदार पुष्प बहु पुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरी वदनाब्ज वृंद सूर्याय दक्ष धरणासकाय श्रीनीलकंठाय विषादजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठ कुंभाध्यव गौतमार्ज मुनीन्द्र देवार्चितशेखराय चंद्रार्क वैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षाक्षरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगंबराय तस्मै अकाराय नमः शिवाय। पंचाक्षरमिदं पुण्यं जपडेत् शिव सन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। ओम नमः शिवाय नमः। सत्कर्म साक्षी ब्रह्मणि। ओम इति गंध पुष्पे क्लीं दक्षिण कालिकाय स्कंदिलाय नमः, पूर्वे मुकुंदाय नमः, ईशानाय नमः, पुरंदराय नमः, उत्तरे ओम ब्रह्मणे नमः, वैवस्वताय नमः, इंदवे नमः। ओम इति गंध पुष्पे आदर सप्तादिभ्यो पीठ देवताभ्यो नमः। ओम सीताय नमः, पीताय नमः, अरुणाय नमः, कृष्णाय नमः, धूम्राय नमः, तीव्राय नमः। ओम तीव्रावै नमः ओम स्फुलिङ्गै नमः ओम रुचिरावै नमः ओम जालिन्यै नमः वह्नियोगपीठाय नमः ओम एते गन्धपुष्पे वामाय नमः ज्येष्ठाय नमः रुद्रै नमः अमृताय नमः ओम वागीश्वरीमृत स्नातानिनेन्दुवरलोचनम् वागीश्वरेण संयुक्तां क्रीडाभार समन्वितां ओम वागीश्वर सहिताय वागीश्वर्यै नमः ओम क्रीं वसट फट अस्त्राय ओम हुं फट क्रव्यादिभ्य स्वाहा ओम अग्नि ज्योतिर्ज्योतिरग्निः स्वाहा सूर्य ज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निवर्चो ज्योतिर्वर्चः स्वाहा सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। ओम भूस्वाहा जंगमनि भुवः जंगमाय ओम सस्वाहा सूर्यां भूर्भुवः स्वाहा अग्निवायु सूर्येभ्यः वास्तानि धर्मा एहनाथं महिमानः सचन् तत्र पूर्वे साध्याः सन्ति देवाः। वन्दे जातवेदौदासन सुवर्णवरभरं समिद्धं विश्वतो मुखः क्रीं स्वाहा। ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादः सभौमिको सर्वतः तद्दुष्टदशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भाव्यम् उतामृतवसि सानो जलन्नेनातिरोहति एतावान् महिमातो जायं स पुरुषः पादो स विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध उदयपुरुषः पादो श्रेयः भवत् पुनः ततो विक्वाम्बका वत्सासनानसने अभि ततो विराजो अधिपुरुषः स जातो अत्यर्च्यत पश्चात् भूमिमतो पुरः तस्मात् जग्यात् सर्वभूतानि सामानि जगिरि छन्दागुसि जगिरि तस्मात् जजु तस्मात् अजायत तस्मात् स्वा अजायन्त जे के च भयादतः गावो हजगिरि तस्मात् तस्मात् जाता अजावयः तञ्जज्ञाम्बरे के प्रोक्षर पुरुषाञ्जातमग्रतः तेन देवा अयजन्त साध्य ऋकस्य पुरुषाम्बरदो कतिधा व्यकल्पयान्ना मुखं किमस्य किं बाहो किमोरो पादा उच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्नः कृतः ऊरो दर्शद्वैश्यः पद्यागुशूद्र अजायत चन्द्रमा मनसो जात चक्षोः सूर्यो अजायत श्रोत्रार्वायुश्च प्राणस्य मुखात् अजायत नाभ्या आसीदन्तरिक्षगो समवर्तता पद्भ्यां भौमिति सह श्रोत्रान् तथा लोकान् अकल्पयान्नः। ॐ नमो कालीरत्नकृतवदाभुजामिष्टदां काञ्चीरत्नकुरहायतां नीलां नेत्रोज्ज्वलां शूलादस्तु सहस्रमण्डितभुजाम् उद्भक्तपीनस्त्रीम् आबद्धामित्रस्मिरत्नमुकुटां वन्दे महेशप्रियाम्। जेभ्यः सर्वकर्माणि साधय साधय स्वाहा। ओम अहं वैश्वानरजातवेदाय वहलैतस्य सर्वकर्माणि साधय साधय स्वाहा। ओम अहं वैश्वानरजातवेदाय वहलैतस्य सर्वकर्माणि साधय साधय स्वाहा। ओम अहं वैश्वानरजातवेदाय वहलैतस्य सर्वकर्माणि साधय साधय स्वाहा। ओम भूस्ताजगंगे भवसदंगाय वायु सर्वेभ्यः। ओम कृष्णकालिके देवी यागच्छयतिष्ठयतिष्ठयसन्निधत्राधिष्ठनम्। ओम कर्महं कुर्विया। ओम व्रतमग्नये नवव्रतमग्नये यागच्छयतिष्ठयतिष्ठयसन्निधत्राधिष्ठनम् भुजं गृहीताम्। ओम प्रेणांग प्रेणांगोऽस्तु सप्तादि सप्तादि सप्तिधारक ध्यान पुष्पम् आम कालिकाग्नये नमः ईश्वरन्द कालिकाग्नये नमः एतत् पुष्पं कालिकाग्नये नमः ईश्वरधूपदीप कालिकाग्नये नमः पवित्रवरदाम्बुल कालिकाय नमः अग्निसृष्टिकृते स्वाहा। ओम ओम स्वाहा। नान्त्वा गणपति गौं हवामहे प्रियानान्त्वा प्रियपति गौं हवामहे निधीनान्त्वा निधिपति गौं हवामहे वसो मम आहाजानि गर्भसमा। तमजासि गर्भधाम्मा ओं गांगणपतये स्वाहा। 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 गणानन्त्वा गणपति को हवामहे प्रियपति को हवामहे निधिनन्त्वा निधिपति को हवामहे वसो मम आहमजानि गर्भधम तमजासि गर्भधम ओं गांगणपतये स्वाहा। ओं भुस्वाहा दंगग्नि भुवस्स दंगवायवि स्वाहा अग्निवायु सरजेभ्यः। ओं गणेश देवाय जग्गे संतुष्ट भव वरदो भव मंगलं विदेहि वरं तदस्तः। ओं सर्वविघ्नविनाशाय सर्वकल्याण हेतवे पार्वती प्रियपुत्राय गणेशाय नमो नमः। ओं भुस्वाहा दंगग्नि भुवस्स दंगवायवि सहस्रग्निवायु सरजेभ्यः। ओं आख्ने रजसा वर्तमानो निरीशयान्नवितान्वतञ्च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन्ना। ओं घ्रीं सूर्याय स्वाहा। घ्रीं सूर्याय स्वाहा। सूर्याय स्वाहा। सूर्याय स्वाहा। सूर्याय स्वाहा। सूर्याय स्वाहा। नमः स्वाहा सूर्याय भूर्भुवः सूर्येभ्यः। ओं भो सूर्य देवाय जग्गे संतुष्टो भव वरदो भव। संकाश्यपेयं महादतिं धन्तारिं सर्वपापविनां प्रणतोऽस्मि दिवाकरः। तकारी भानुशशि भूमि सुतो बुधस्य गुरुस्य शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ओं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादः सभोमितो सर्वदृष्टदशाङ्गुलम्। ओं नारायणाय स्वाहा। परमं परगुं सदा पश्यन्ति सूरयः दिवेव दक्षिणा। ॐ नारायणाय स्वाहा। परमं परगुं सदा पश्यन्ति सूरयः दिवेव दक्षिणा। ॐ विष्णवे नारायणाय स्वाहा। परगुं सदा पश्यन्ति सूरयः दिवेव दक्षिणा। विष्णवे नारायणाय स्वाहा। परमं परगुं सदा पश्यन्ति सूरयः दिवेव दक्षिणा। विष्णवे नारायणाय स्वाहा। सदा पश्यन्ति सूरयः दिवेव दक्षिणा। विष्णवे नारायणाय स्वाहा। परमं परगुं सदा पश्यन्ति सूरयः दिवेव दक्षिणा। विष्णवे नारायणाय स्वाहा। परमं परगुं सदा पश्यन्ति सूरयः दिवेव दक्षिणा। विष्णवे नारायणाय स्वाहा। परमं परगुं सदा पश्यन्ति सूरयः दिवेव दक्षिणा। विष्णवे नारायणाय स्वाहा। ओं भुस्सादंगग्नि भुवस्सदंगवायवि स्वाहा अग्निवायु सूर्येभ्यः। नारायण यजग्गे संतुष्टो भव वरदो भव। ओं जय शङ्खगदाधर नीलकलेवर पीतपदाम्बरे पदं जय चन्दनचूर्चित कुण्डलमण्डित कौस्तुभशोभित देहि पदं जय पङ्कजलोचन विमान पापविखण्डन देहि पदं भक्तजनाश्रय नित्यसुखालय अन्तिम बान्धव देहि पदं जय नीतानिरामय दीनाय माधव सुगमनाय देहि पदं जय सत्य सनातन दुर्गति भञ्जन सज्जन जन देहि पदं जय शङ्ख गदाधर नीलकरीवल पीतपदाम्बर। देहि पादम्। ॐ शिवाय भो भो शिवदेव। ॐ शिवाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनां वा उर्वारुकमिव बन्धनामित्योर्मुक्षीयमामृतात्। ॐ शिवाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनां वा उर्वारुकमिव बन्धनामित्योर्मुक्षीयमामृतात्। शिवाय स्वाहा। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनां वा उर्वारुकमिव बन्धनामित्योर्मुक्षीयमामृतात्। ॐ नमः शिवाय स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनां তাম্রকুণ্ড আছে না আপনাদের? তাম্রকুণ্ড আছে? महे सुगन्धिं पुष्टिवर्धनां वा उर्वारुकमिव बन्धनामित्योर्मुक्षीयमामृतात्। ॐ शिवाय स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनां वा उर्वारुकमिव बन्धनामित्योर्मुक्षीयमामृतात्। ॐ शिवाय स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनां वा उर्वारुकमिव बन्धनामित्योर्मुक्षीयमामृतात्। शिवाय स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनां वा उर्वारुकमिव बन्धनामित्योर्मुक्षीयमामृतात्। ॐ नमः शिवाय स्वाहा। ॐ नमस्ते मन्यव उतो दैखवे नमः बाह्यामुदते नमः तनोरघोरा पापकाशिनी तया सर्वा सन्तवया गिरिसन्ताभिचाकसीः रस्तभि शिवाङ्गे तदाङ्गोर्माहिकंसेः पुरुषं जगत श्रीन वचसा गिरिसाक्षा वदामसि तथा सर्वजगदास्मकौ सुमना असुता तदधिवक्ता प्रथमो जयप्राधिकका अहि ससराञ्जं भयं सर्वा सजातु धान्यो धरा पराशुभा। ॐ साम्बा शिवाय स्वाहा। ॐ भूस्वाहा। ॐ भुवः स्वाहा। ॐ सस्वाहा। ॐ अग्निवायु सर्वेभ्यः। ॐ भो भो शिवदेवाय जगके सन्तोषो भवावतु भवा। तवे निवेदयामि चरमाणं तं गतिं परमेश्वरः करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवामि सरितां नमामि। ब्रह्ममुरारिसुराचितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं प्रणमामि सदा शिवलिङ्गं देवमुनिप्रभरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत् प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत् प्रणमामि सदा शिवलिङ्गं कनकमहामुनिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं सकसुजाग्रविनाशनलिङ्गं तत् प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सच्चित्पापविनाशनलिङ्गं तत् प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिविभाकरलिङ्गं तत् प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिराजितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदिगेश्वरसेवितलिङ्गं तत् प्रणमामि सदा शिवलिङ्गम्। ओय जगदम्ब कदम्ब कदम्ब वनप्रियवासिनि हासरते शिखरि शिरोमुनि तुङ्ग हिमालय शृङ्ग निजालय मध्यगति मधु मधुरे मधु कैटव गञ्जिनि कैटव वञ्जिनि रासरति कैटव वञ्जिनि रासरति। जय जय हे महिषासुरमर्दिनि राम्यकवर्दिनि शैलसुते। जय जय हे महिषासुरमर्दिनि राम्यकवर्दिनि शैलसुते। ओय शतखण्ड विखण्डित रुण्ड विसुन्दित सुण्ड गजाधिपते रिपु गज दण्ड विदारण चण्ड पराक्रम सुण्ड मृगाधिपते निज भुज दण्ड निपातित खण्ड विपातित मुण्ड भटाधिपते विपातित मुण्ड भटाधिपते। जय जय हे महिषासुरमर्दिनि राम्यकवर्दिनि शैलसुते। जय जय हे महिषासुरमर्दिनि राम्यकवर्दिनि शैलसुते। ऐरन दुर्मद शत्रुवधोदित दुर्धर निर्झर शक्तिभृते चतुर विचार धुनीर महाशिव दूत कृत प्रमथाधिपते ऋत दुरिता दुरिशासन दुर्मति दानवहूत कृतान्तकते दानवदूत कृतान्तकते। जय जय हे महिषासुरमर्दिनि राम्यकवर्दिनि शैलसुते। जय जय हे महिषासुरमर्दिनि राम्यकवर्दिनि शैलसुते। ओम नमः सूर्याय पार्श्वे नक्षत्राणि रूपवसुनो व्यातं ओम श्री लक्ष्मी स्वाहा। ओम श्री लक्ष्मी स्वाहा स्वाहा स्वाहा। ओम श्री लक्ष्मी स्वाहा। ओम स्वाहा सूर्याय सरयसा वर्तमानो निवेशयान्नमितन्मतं च हिरण्येन सविता न देवो जाति भुवनानि पश्यन्ना। स्वाहा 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 बुधाय स्वाहा स्वाहा बृहस्पतये स्वाहा बृहस्पतये स्वाहा शुक्राय स्वाहा शुक्राय स्वाहा स्वाहा सरेश्वराय स्वाहा सरेश्वराय स्वाहा सरेश्वराय स्वाहा स्वाहा राहवे स्वाहा वे स्वाहा स्वाहा केतवे स्वाहा केतवे स्वाहा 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 ओम पंचलोकपालेभ्य स्वाहा ओम इष्टदेवताय स्वाहा कुलदेवताय स्वाहा देवताय स्वाहा ग्रामदेवताय स्वाहा वासुदेवताय स्वाहा ओम कुलदेवताय स्वाहा ओम आदित्यादि नवग्रह स्वाहा ओम इंद्रादि स्वाहा वशेश्वरेभ्य स्वाहा कल्याणि स्वविद्याभ्य स्वाहा ओम चतुष्षष्टियोगिभ्य स्वाहा ओम श्रीमन् महागणाधिपति स्वाहा लक्ष्मीनारायण स्वाहा उमामहेश्वराय स्वाहा दानहीरभ्यं स्वाहा सर्वेभ्यो स्वाहा सर्वाभ्यो स्वाहा। गुरवे स्वाहा परम गुरवे स्वाहा परापर गुरवे स्वाहा परमेश्वर गुरवे स्वाहा मामनसाय स्वाहा संस्कृताय स्वाहा जांगजाय स्वाहा विजयाय स्वाहा अग्निसृष्टिकृते स्वाहा। पंपिंग भू साक्षपेन साक्षपेन अजरुणा छाया सदा सुतारि सप्ताय दास ध्यान पुष्पादायन सर्वद विडागण तो पुष्पादायन सदुपुत विडागण नमः य हविन विडागण स्वाहा सवित फलदाम पुष्पिता संस्कृत विडागण स्वाहा। এসে দিতে হবে, বসে দিয়ে উঠতে হবে। ओम पूर्णमिदं पूर्णामिदं पूर्णात् पूर्णमिदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति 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 भवतु, सर्वार्थ शांति भवतु। ओम वसोः पवित्रमसि रम वसोः पवित्रमसि सहस्रधारं देवस्त्वा सविता पुनातु वसोः पवित्रेण सदा तस्वा कामदुच्छां पूर्णादर्भिपरापत सुपूर्णा पुनरापत भस्मेव विक्रीणावह इखमोर्जगों सदग्रतो स्वाहा। ब्रह्मोऽपि ब्रह्माग्नो ब्रह्मणाहुतां ब्रह्मैव तेन गन्ताभ्यां ब्रह्म सबीजं कर्मावहि तेजस्विनावधीतमस्तु मा विद्विषावहि। ओम शांति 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 सुशांतिर्भवतु, सर्वारिष्ट शांतिर्भवतु। सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखदा भवेत्। ओम चतुर्वदन सर्वस्य चतुर्वेद कुटुम्बिनी बीजानस्य सत्कर्म ब्रह्मणि नमः। तमग्ने सर्वभूतानां अंशस्य दिवावकां भव्यं वहतु प्रजानां मतः शान्तिः। स्वयच्छमे पिंगाक्षलयित ग्रीवा प्रतापिं सुखासन साक्षित्वं पुण्यपापानां धनञ्जय नमस्तुते। चतुर्भिश्च चतुर्भिश्च दाभ्या पञ्चभिरेव च भूयतेव परज्यास्मात् तस्मात् यज्ञात्मने नमः। बोलो यज्ञ पुरुष भगवान की जय। ओम राजाधिराजाय पशज्जसायिने नमो वयं वैश्रवणाय कुर्महे समे कामान् काम कामाय मध्यं कामेश्वर वैश्रवणदातो कुबेराय राज्यं भोज्यं स्वराज्यं वैराज्यं पारमिष्टं राज्यं महाराज्यमाधिपत्यमय सबद्ध पर्यान्तात् एकरादिति तदप्रेत श्लोक भृगीतो मनस्तरसाङ्गेः आवीक्षितस्य कामप्रे विश्वे देवा सभासदेति। ओम विश्वतचक्षरुतो विश्वतो मुख विश्वतो बाहुरुतेश्वरस्मात् संबाहव्यान् धमति सम्पदत्वे द्यावा भूमिं जयन् देवैकः। हरि ओम एकदन्ताय विद्महे वक्रतुण्डाय तन्नो दन्ति प्रचोदयात्। सेवन्ते कामकोलाचां पाकपाटलाब्जै पुण्डां गजाते करवेलरसालपुष्पै बिल्वा प्रबाल तुलसी दलमञ्जरेभिः तां पूजयामि जगदे सरमे प्रसीद। नाना सुगन्धि पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिमया दत्त गृहाण परमेश्वर परमेश्वर। गच्छ कस्य पितृत्वं शीतला भव ब्रह्मण कमस्य ब्रह्मण कमस्य ब्रह्मण कमस्य। ओं कस्वस्त्रायुखं यद्देवानां त्रायुखं तद्देवानां त्रायुखं।